वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघुमञ्जुषा नामके ग्रन्थे समासादि वृत्त्यर्थ विचारमधिकृत्य अध्यापयिष्यामि। तत्र समासादि वृत्त्यर्थ विचारे अयं प्रथमः पाठः भवति। अत्र ये विचारणीयाः अंशाः वर्तन्ते ते इत्थं सन्ति। तत्र आदौ वृत्तिस्वरूपं, तत्र वृत्तेः द्वैविध्यं जहत् स्वार्थात्वम् अजहत् स्वार्थात्वं च। ततः समासे विशिष्टा शक्तिः, अनन्तरं व्यपेक्षावादीनां मतनिरूपणं, व्यपेक्षा पक्ष समर्थनाय व्यपेक्षावादीनां युक्ति प्रदर्शनं च। इतः पूर्वस्मिन् पाठे भवद्भिः नामार्थः कः इत्यधीतमासीत्। तत्र नाम्नि उच्चारिते स्वार्थ द्रव्य लिंग संख्या कारकाणां क्रमिकोपस्थित्या एतत् पंचकं मिलित्वैव पंचकं प्रातिपदिकार्थः इति सिद्धान्तश्च उपस्थापितः। अनया रीत्या सामान्यतः नामार्थं निरूप्य समासस्यापि नामविशेषत्वात् तदर्थोऽपि ज्ञातव्यः इति तदर्थं ग्रन्थकारेण ग्रन्थान्ते समासादिवृत्त्यर्थविचारः आरब्धः। अत्र आदिपदेन कृत्तद्धित एकशेष सनाद्यन्त धातुरूपाः अन्याः चतस्रः वृत्तयः ग्राह्याः। प्रसिद्धमेतत् यद् वृत्तयो भवन्ति पंच। यथा हि उक्तं कृत्तद्धित समास एकशेष सनाद्यन्त धातुरूपाः पंचवृत्तयः। तत्र का नाम वृत्तिः इत्युक्ते परार्थाभिधानं वृत्तिः इति वृत्तेः लक्षणं भवति। अर्थात् प्रत्ययान्तरभावेन अन्यपदार्थान्तरभावेन वा यो विशिष्टः अर्थः सः परार्थः। परार्थः अभिधीयते येन इत्यर्थे करणे ल्युटि परार्थाभिधानम् इति शब्दस्य व्युत्पत्तिः भवति। अतएव तिङन्तस्य वृत्तिरिति व्यवहारः नैव क्रियते, तत्र एकार्थिभावाभावात्। इदं लक्षणं समर्थ पदविधि इति सूत्रे भाष्ये दृश्यते। तत्र कैयटः परस्य शब्दस्य यो अर्थः तस्याभिधानं शब्दान्तरेण यत्र सा वृत्तिः इत्यर्थः। यथा राजपुरुष इत्यत्र राजशब्देन वाक्यावस्थायाम् अनुक्तः पुरुषार्थो विधीयते इति। तत्र कैयटेन उक्तं पंचवृत्तयः इति व्यवहारस्तु प्राचीनमतानुसारेण यतः नव्यास्तु एकशेषस्य वृत्तित्वं नाभ्युपगच्छन्ति, परार्थान्वित स्वार्थोपस्थापकत्व रूप वृत्तित्वस्य तत्र अभावात्। परन्तु द्वन्द्वापवादतया एकशेषस्यापि वृत्तित्वम् उचितमिति अन्ये केचित् वदन्ति। अस्तु, तत्र अनया रीत्या समासोऽपि वृत्तिषु अन्यतमः इति भवतां स्पष्टम्। अत्रापि धात्वर्थकारकार्थवत् नैयायिकमीमांसकादीनां शाब्दिकैः मतभेदः दृश्यते महान्। अतः तन्मतालोचना पूर्वकं शाब्दिक सिद्धान्तम् उपस्थापयितुम् अस्य प्रकरणस्य आरम्भः कृतः ग्रन्थकारेण। एवञ्च पाठेऽस्मिन् मुख्यांशाः भवन्ति यथा पूर्वं सूचिताः। जहत् स्वार्थ अजहत् स्वार्थ स्वरूपं, व्यपेक्षावादीनां नैयायिकमीमांसकानां मतानुवादः, व्यपेक्षावादिनं प्रति आक्षेपः वैयाकरणानां, ततः तेषां स्वमतसमर्थनाय युक्तिप्रदर्शनम् इत्यादयः। तत्र उपोद्घाते समासादिवृत्त्यर्थविचारः इत्युक्ते वृत्तिः नामका इति सूचितम्। समासादिवृत्त्यर्थः इति प्रकरणस्य नामधेयं वर्तते। तत्र आदिपदेन कृत्तद्धित समास एकशेष सनाद्यन्त धातुरूपाः पंचवृत्तयः गृह्यन्ते इत्यपि तत्र निरूपितं। वृत्तिः इति पदस्य परार्थाभिधानम् इत्यर्थः। तत्र परस्य इत्युक्ते अन्यस्य नाम अवयव पदार्थ इतरस्य अर्थस्य अभिधानं परार्थाभिधानम् इति एका व्युत्पत्तिः। परस्य नाम विशिष्टस्य अवयव पदार्थ सहितस्य
अर्थस्य अभिधानम् इति परार्थाभिधानम् इति व्युत्पत्तिः अन्या। इममेव व्युत्पत्तिभेदमाश्रित्य इयं वृत्तिः द्विविधा भवति इति ग्रन्थकारः वृत्तेः भेदद्वयं निरूपयति आदौ जहत्स्वार्थ अजहत्स्वार्थेति। अधुना जहत्स्वार्थ अजहत्स्वार्थ निरूपणं क्रियते, तत्र उभयोः अपि स्वरूपं कीदृशमस्ति इति सोदाहरणं प्रस्तूयते। तत्र जहत्स्वार्थ इति बहुव्रीहि समासपदम्। जहति पदानि स्वार्थं यस्यां सा वृत्तिः जहत्स्वार्था वृत्तिः इति कथ्यते। वस्तुतस्तु जहति नाम त्यजन्ति स्वानि वृत्तिघटकीभूतानि पदानि यं सः जहत्स्वः नाम अर्थः तादृशः अर्थः यस्यां सा जहत्स्वार्था वृत्तिः इति वृत्तिः अन्यपदार्थः। अत्र जहति इति शत्रुन्तं भवति न तु तिङन्तम् इति तत्र ज्ञातव्यं, तत्र भ्रान्तिः मास्तु। तेन अवयवानां वृत्तिघटकानां पदानां योऽर्थः तन्निरपेक्षत्वे सति तत्समुदायार्थबोधकत्वम् इति जहत्स्वार्थायाः लक्षणं पर्यवस्यति। तदुक्तं ग्रन्थे मूले एव अवयवार्थनिरपेक्षत्वे सति समुदायार्थबोधिकात्वं जहत्स्वार्थात्वम्। एवमेव न जहत्स्वार्थ अजहत्स्वार्थ इति अत्र अजहत्स्वार्थायाः स्वरूपविषये पश्यामः। नै तत्पुरुषगर्भित बहुव्रीहि समासो अयम् अजहत्स्वार्थ इति। अत्रापि पूर्ववत् समास विग्रहादि ज्ञातव्यं, तथा च अवयवपदानां योऽर्थः तत्संवलित समुदायार्थबोधकत्वम् इति अजहत्स्वार्थायाः लक्षणं सिद्धं भवति। एतदेव उक्तं मूले ग्रन्थकारेण अवयवार्थसंवलित समुदायार्थबोधिकात्वम् अजहत्स्वार्थात्वम् इति। अत्र लक्षणे नाम उभयत्रापि जहत्स्वार्थ अजहत्स्वार्थ उभयत्रापि लक्षणे स्वशब्दः आत्मीयपरः, अर्थस्य आत्मीयञ्च पदमेव भवति। एवञ्च जहत्स्वार्थात्वम् एकार्थीभावः इति फलितम्, अजहत्स्वार्थात्वञ्च व्यपेक्षा। अतएव जहत्स्वार्थावृत्तिः समासादिवृत्तावेव तत्रैव एकार्थीभावस्य सत्त्वादित्युच्यते। एकार्थीभावपक्षे समुदायस्यैव विशिष्टार्थोपस्थापकत्वम् अवयवभूतानि पदानि स्वार्थोपस्थापने असमर्थानि अतः तेषां निष्फलत्वम् अनर्थकत्वञ्च इति ज्ञातव्यम्। व्यपेक्षापक्षे परस्पर अपेक्षत्वरूप व्यपेक्षात्वस्य संभवात् तत्पक्षे अवयवाः स्वार्थोपस्थापका एव, तथा च स्वार्थ पर्यवसायीनां पदानाम् आकांक्षादिवशाद्यः परस्परान्वयः सह व्यपेक्षा इति कथ्यते। एतत् उदाहरणेन इतोपि स्पष्टं भविष्यति। तथा हि रथन्तरं नाम सामभेदः, एवमेव शुश्रूषा इति सेवा इति कथ्यते इत्यादीनि जहत्स्वार्थायाः उदाहरणानि भवन्ति। अत्र रथोपपदात् त्रिधातोः खचि सिद्धः रथंतर शब्दः अवयवभूतयोः रथस्य तृ इत्यस्य च अर्थमुपेक्ष्य तद्विलक्षणं सामगान विशेष रूप समुदायार्थं बोधयति। अत्र अवयवयोः रथतर शब्दयोः अर्थस्य निरपेक्षैव, एवञ्च अवयवार्थ निरपेक्षत्वे सति समुदायार्थ बोधकत्वम् अत्र समन्वितम्। एवमेव शुश्रूषा इत्यत्रापि श्रुधातोः सनिसिद्धः शब्दोऽयं श्रुधातोः श्रवणार्थं नापि सनः इच्छारूपार्थमेव बोधयति, अपितु तद्विलक्षणं सेवार्थमपि बोधयति। एतावता जहत्स्वार्थायाः उदाहरणविषये उक्तं। राजपुरुष इत्यादिकं तु अजहत्स्वार्थावृत्तेः उदाहरणानि। तथा तत्र प्रकृते राज्ञः पुरुषः इति पदद्वययोगेन षष्ठी तत्पुरुषात् सिद्धः शब्दोऽयम् एकतः राजसंबद्ध पुरुष रूपावयवार्थं बोधयति, बोधयति च समुदाय बोध्यं राजसेवक रूपार्थमपि। तेन राजसंबंध भिन्नस्य पुरुषस्य बोध्यतया अवयवार्थ संवलित समुदायार्थ बोधकत्वं स्पष्टमेव अत्र अनया रीत्या उदाहरणेन स्पष्टं जातं भवतां। यद् वृत्तौ विशिष्टा काचित् शक्तिः भवति,
तदेव विस्तरेण अधुना कथ्यते। एवञ्च समासे नाम वृत्तौ, समास इति पदम् उपलक्षणं वृत्तेः, तस्माद् वृत्तौ काचित् विशिष्टा शक्तिः भवति। तत्र विशिष्टशक्तिस्वीकारपक्षे अस्माभिः अधुना प्रकरणम् आरभ्यते। एवं राजपुरुषाद्युदाहरणैः भवतां स्पष्टं यत् समासे विशिष्टा शक्तिः स्वीक्रियते। तद्मूले कथयति ग्रन्थकारः, समासादि पंचसु विशिष्टे एव शक्तिः न तु अवयवे इति। विशिष्ट शक्ति अंगीकारादेव महाभाष्ये सामर्थ्यं व्यपेक्षा इति कल्पे अथैतस्मिन् व्यपेक्षायां सामर्थ्ये योऽसौ एकार्थी भावकृतः विशेषः स वक्तव्यः इत्युक्तम्। एकार्थी भावकृत विशेषाः के भवन्ति इत्युक्तौ धवखदिरौ इत्यत्र साहित्यं नाम सह विवक्षा, अयञ्च अयं च इति निपातवाच्यः इतरेतर योगरूपः नाम धवश्च खदिरश्च इत्यत्र यः चकारः वर्तते तेन चकारेण निपातेन वाच्यः इतरेतर योगरूपः। एकार्थी भाव महिम्ना समासे तस्य अश्रवणेपि तदर्थः गम्यते। व्यपेक्षायां तु परस्पर अपेक्षत्व रूपत्वाद् अवयवाः स्वार्थोपस्थापका एव भवन्ति, तथा च स्वार्थमात्र पर्यवसायिनां पदानाम् आकांक्षादिवशाद्यः परस्परमन्वयः तस्यैव व्यपेक्षा सामर्थ्य व्यवहारः इति चार्थ विशिष्येन यत्नेन वक्तव्यः। नाम चकारस्य अयमर्थः भवति इति तत्र यत्नः अपेक्षितः वक्तुम्। एकार्थी भावे तु न तथा, तत्र चकारं विनापि तस्य अर्थस्य अवगमः अनुभवसिद्धः एव। एवमेव निष्कौशाम्बिः इत्यत्र निष्क्रान्तः कौशाम्ब्याः इति क्रान्ताद्यर्थः एकार्थी भाव महिम्ना लभ्यः। व्यपेक्षायां पुनः सामर्थ्ये सोऽपि वक्तव्यः भवति यत्नेन। एवमेव गोरथ इत्यत्र वक्तव्यं। गोरथ इत्युक्ते गोभिर्युक्तः रथः इत्यत्र एकार्थी भाव महिम्ना लभ्यः युक्तार्थः। व्यपेक्षायां पुनः सामर्थ्ये युक्तोऽर्थः अधिकतया वक्तव्यः। एवमेव घृतघटः। घृतघटः इत्यत्र घृतपूर्णः घटः इत्यर्थः। स च एकार्थी भाव महिम्ना सुलभतया प्राप्यते। व्यपेक्षायां तु पुनः सामर्थ्ये पूर्णरूपार्थः अवश्यं वक्तव्य एव भवति। एवमेव गुडधाना इत्यत्र गुडमिश्रिताः धानाः इत्यर्थोऽपि एकार्थी भाव महिम्नैव लभ्यते। व्यपेक्षायां पुनः सामर्थ्ये मिश्रणरूपार्थः अधिकयत्नेन वक्तव्यः। केशचूडः इत्यत्रापि केशानां संघातः चूडा यस्य इत्यर्थः एकार्थी भाव महिम्ना प्राप्यते। व्यपेक्षायां पुनः सामर्थ्ये संघात रूपार्थः तत्र वक्तव्यः भवति। एवमेव अन्यत्रापि सुवर्णालंकारः इत्यत्र सुवर्णस्य विकारः अलंकारः इत्यर्थः एकार्थी भाव महिम्ना लभ्यः। अस्मन्मते व्यपेक्षायां पुनः सामर्थ्ये विकार रूपार्थः वक्तव्य एव भवति। द्विदशाः इत्यत्रापि द्विः आवृत्ता दश इत्यर्थः। अत्र द्विशब्दात् आवृत्त्यर्थे विहितस्य सुच् प्रत्ययस्य लोपः एकार्थी भाव महिम्ना लभ्यः। व्यपेक्षायां पुनः सामर्थ्ये सुच् प्रत्यय लोपः वक्तव्यः। अन्यत्रापि सप्तपर्णः इत्यत्र प्रतिपर्व सप्त सप्त पर्णानि यस्य इति वीप्सार्थः यः वर्तते अयं च वीप्सार्थः एकार्थी भाव लभ्य एव भवति। व्यपेक्षायां सामर्थ्ये तु वीप्सार्थः अधिकतया वक्तव्यः भवति। अत्र प्रदर्शितेषु सर्वेष्वपि उदाहरणेषु ये संघाताद्यर्थाः ते सर्वेपि एकार्थी भाव सामर्थ्यकृत विशेषा भवन्ति। व्यपेक्षायां सामर्थ्ये तु एते शब्दाः तत्तत् समभिव्याहारवशात् एतादृशार्थबोधका इति वा लक्षणावृत्त्या वा सोऽर्थः कल्पनीयः इति अधिकतया वक्तव्यम् इति गौरवमेव। अतः एकार्थी भाव सामर्थ्ये अंगीकृते तु वृत्तिषु यावान् विशेषः लक्ष्यते सः सर्वोऽपि एकार्थी भावकृतः विशेषः इति विशिष्टशक्ति स्वीकारस्य प्रयोजनतया वक्तुं शक्यमिति तत्र भाष्यकाराणाम् आशयः। इत्थम् एकार्थी भावकृतान् विशेषान् उदाहरणमुखेन प्रदर्श्य एकार्थी भाव सामर्थ्ये विशिष्टशक्ति रूपे एव वृत्तिरिति स्वसिद्धान्त स्थापनात् परं परमत
प्रतिषिद्धम अनुमतं भवति इति न्यायेन स्वसिद्धांत दार्ढ्याय परोक्तं व्यपेक्षावादि मतं खण्डयितुं तन्मतमधुना अनुवदति ग्रंथकारः। तत्र व्यपेक्षावादिनां यद् मतं वर्तते तस्य अनुवादः एवमस्ति। नैयायिकाः मीमांसकाश्च व्यपेक्षा एव सामर्थ्यम् इति वदन्ति। अतएव तेषां व्यपेक्षावादिनः इति व्यवहारः। तेषां मतं तु इत्थं वर्तते, समासे शक्तिः न कल्प्या। यतः एकार्थी भाव स्वीकुर्वाणानाम् अस्माकं मते समासे विशिष्टा शक्तिः वर्तते। नैयायिकाः मीमांसकाश्च समासे शक्तिः न कल्प्या इति वदन्ति। तत्र लाघवं च प्रदर्शयन्ति, तत्सर्वम् अग्रे निरूप्यते। एवञ्च व्यपेक्षावादिनां मते समासे शक्तिः न कल्प्या। अत्र समासपदस्य वृत्तिसामान्यमर्थः इति यथा पूर्वमुक्तं तथैव अत्रापि स्वीकार्यं। राजपुरुष इत्यादौ तत् कथं तत्र पृथक् शक्तिः न कल्प्या इत्युक्ते, राजपुरुष इत्यादौ राजपदस्य लक्षणया राजसंबंधी अर्थः। तस्य अभेदेन पुरुषे अन्वयात् राजसंबंधवदभिन्न पुरुष इति बोधः भवति। एवञ्च राजपदस्य राजसंबंधिनी लक्षणायां संबंधभान संभवे तदर्थं समुदाय शक्ति कल्पना अनावश्यकी। समासादौ लक्षणा स्वीकारादेव राजपुरुष इत्यत्र राजपदार्थः राजसंबंधी। तत्र एकदेशः राजन् शब्दः तस्मिन् ऋद्धस्य इत्यादि पदं विशेषणतया नान्वेति, पदार्थः पदार्थेन अन्वेति न तु पदार्थेकदेशेन इति न्यायात्। तथा सविशेषणानां वृत्तिः न वृत्तस्य च विशेषण योगो न इति वचनाच्च। विशेषणयुतस्य पदस्य वृत्तिः समासादिः न भवति। समासे कृते समस्तं पदं यद्भवति तत्र विशेषणस्य अन्वयः न भवति, योगो न भवति इति तस्य न्यायस्य अर्थः। अत्र व्यपेक्षावादिनं प्रति प्रश्नः अधुना उत्थाप्यते। यदि समासे शक्तिः न कल्प्यते, लक्षणया एव तत्र निर्वाह संभवः भवदुक्तरीत्या, तथा सति घनश्यामः निष्कौशाम्बिः गोरथ इत्यादौ घनादेः शब्दस्य घनसदृशे लक्षणा इत्यादि रीत्या लक्षणांगीकारात् इवादि निपातानां प्रयोगापत्तिः इति अयं प्रश्नः, अयम् आक्षेपः व्यपेक्षावादिनं प्रति उत्थापितः। तत्र व्यपेक्षावादी किं समाधत्ते तत् पश्यामः। घनश्यामः निष्कौशाम्बिः गोरथ इत्यादौ घनादेः शब्दस्य घनसदृशे लक्षणा इत्यादि रीत्या लक्षणांगीकारात् इवादि निपातानां प्रयोगापत्तिरापाद्यते। भवता एकार्थी भाव पक्षमंगीकुर्वता सा न भवति। कथम् इत्युक्ते सादृश्याद्यर्थस्य लक्षणयैव उक्तत्वात्। उक्तार्थानाम प्रयोगः इति नियमात् घनादिपदैरेव लक्षणावृत्त्या सादृश्याद्यर्थाः उक्ताः भवन्ति। अतः पुनः तदर्थे शब्दप्रयोगः न करणीयः इत्यर्थकात् न्यायात् न इवादि प्रयोगापत्तिः। एतावता व्यपेक्षावादिनां यद्मतमासीत् तस्य अनुवादः कृतः। अतः परं व्यपेक्षावादिनः स्वमते लाघवमस्ति इति प्रदर्शयितुं तत्र काश्चन युक्तयः वर्तन्ते, ताः प्रदर्शयन्ति व्यपेक्षावादिनः। तद्यथा वृत्तौ लक्षणया विशिष्टशक्त्यस्वीकारात् लाघवम्, तथैव वृत्तौ शक्त्यस्वीकारात् समासवैकल्पिकत्व साधनार्थं विभाषा इति सूत्रं नावश्यकम् इत्यपि लाघवं वर्तते। प्रथमं तु तत्र शक्तिः पृथक्तया नाङ्गीकार्या इत्येकं लाघवम्। अनन्तरं समासवैकल्पिकत्व साधनार्थं विभाषा इति यत् सूत्रम् आरब्धं पाणिनिना तत्सूत्रमपि अनपेक्षितम्। तत्र राजसंबन्धभिन्नः पुरुषः इति बोधनाय इच्छा यदा वर्तते तदा राजपुरुष इति समस्तपदं, राजसंबन्धवान् पुरुष इति बोधनाय इच्छा यदा वर्तते तदा राज्ञः पुरुषः इति वाक्यम् इति प्रयोगव्यवस्थायाः संभवात् विभाषा इति सूत्रम् अनावश्यकम् इति तेषाम् आशयः। एवमेव पंकजादि शब्दे समुदाय शक्तिः वर्तते
तं दृष्टान्तमाश्रित्य समासे खलु भिन्नैव शक्तिः पंकज शब्दवतिति समासेऽपि समुदाय शक्तिः कल्प्यते शाब्दिकैः तद्वक्तव्यस्यापि अपेक्षा नास्ति। पंकजादि पदे अवयव शक्तिम् अजानतोऽपि पुरुषस्य पद्मत्वावच्छिन्न विषयकः बोधः अनुभव सिद्ध एव। तर्हि तत्र विशिष्टा शक्तिः किमर्थम् अंगीकार्या इति अभिप्रायः। पंकजादि स्थले तु शक्तिज्ञानाभावात् शक्यस्य अर्थस्य अनुपस्थितिः इत्यतः शक्य संबंध रूप लक्षणायाः कल्पयितुम् अशक्यतया लक्षणया पद्मरूपार्थ बोधः नैव संभवति। अतः तत्र समुदाय शक्तिरावश्यकी। परन्तु इयं स्थितिः राजपुरुष इत्यादौ समासादिवृत्तिषु नास्ति। तत्र राजपुरुष इत्यादौ राजाद्यवयवार्थ शक्तिग्रहाभावे लक्षणया विशिष्टार्थबोधः संभवात् राजपदादि शक्त्यग्रहे न राजपुरुष इत्यादिषु राजसंबंध्य भिन्नः पुरुषः इति शाब्दबोधः संभवः। यतः अवयव शक्ति ज्ञानाभावः ततः शाब्दबोधाभावः इत्युक्ते अवयव शक्ति ज्ञानस्य विशिष्टार्थबोध प्रयोजकत्वादेव इति कार्यकारण भाव स्वीकारादेव न राजपुरुष इत्यादौ राजसंबंध्य भिन्नः पुरुषः इति शाब्दबोधस्य संभवः इति अस्याः पंक्तेः आशयः। एतादृशस्थले अवयव शक्ति ज्ञानाभाव दशायां शाब्दबोधाभावः सर्वानुभव सिद्धः। तेन तत्र समुदाय शक्तिः स्वीकर्तुं न शक्यते इति तेषाम् आशयः। परन्तु नैयायिक मते राजपुरुषादि स्थले अवयवशः शक्त्यभावेपि प्रत्येकं ज्ञानाभावात् अर्थज्ञानाभावे लक्षणयैव अपेक्षितार्थस्य ज्ञानं कर्तव्यम्। अतः अत्र निर्वाहः संभवति समुदाय शक्त्यभावेपि इति दृष्टान्त दार्ष्टान्तिकयोः वैषम्यं प्रतीयते एव। एतत् प्रसंगादुक्तं भवतां ज्ञानाय यद् व्यपेक्षावादिना समुदाय शक्तिं निराकर्तुं यः दृष्टान्तः प्रदर्शितः सः न समीचीनः। अग्रे अस्माभिः निराकरिष्यते विस्तरेण व्यपेक्षावादिमतं। तत्र इतोपि स्पष्टतरा प्रतिपत्तिः भवतां भविष्यति। अत्र पूर्वपक्षिणः आक्षेपः पुनः व्यपेक्षावादिनं प्रति एवमस्ति। चित्रगुरित्यादौ लक्षणा संभवेपि अषष्ठ्यर्थ बहुव्रीहौ लक्षणा न संभवति इति आक्षेपः। अस्य अभिप्रायः चित्रगुः इत्यत्र षष्ठ्यर्थ बहुव्रीहौ गोशब्दस्य गोस्वामिनी लक्षणया चित्रशब्दस्य तत्र अन्वये चित्रगोस्वामी रूपे अर्थे कथंचित् सिद्धेपि द्वितीयाद्यर्थ बहुव्रीहि विषये नामार्थयोः अभेदेन अन्वयः इति न्यायात् प्राप्तोदको ग्रामः इत्यत्र प्राप्तिकर्तृभिन्न अभिन्नम उदकम् इत्यादि बोधात् परं प्राप्तिकर्तृभिन्न उदक संबंधिनि ग्रामे लक्षणा स्वीकारेपि उदककर्तृ प्राप्तिकर्म ग्रामः इत्यर्थः न सिद्ध्येत। प्राप्त इत्यत्र तप्रत्ययस्य गत्यर्थकर्म इत्यादि सूत्रात् कर्तृर्थत्व स्वीकारात् तप्रत्ययस्यैव कर्मणि लक्षणा इत्युक्ते समानाधिकरण नामार्थयोः अभेदान्वय नियमस्य भंगापत्ति रूप दोषः। अथ उदकाभिन्न कर्तृका प्राप्तिरिति बोधोत्तरं प्राप्ति संबंधी ग्राम इति लक्षणा स्वीकारादिष्टार्थ लाभः इति चेत् प्राप्तेः धात्वर्थस्य तप्रत्ययार्थ कर्तृनिरूपितं विशेष्यत्वम् अंगीकर्तव्यं स्यात्। तेन प्रकृति प्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यमिति न्यायस्य विरोधः प्राप्नोति। तथैव धात्वर्थस्य विशेष्यत्वे तस्यैव प्रकृते नामार्थत्वात् उदकेन सह अभेदान्वयः वक्तव्यः स्यात्। एतस्य सर्वस्य परिहारः कथम् इति पूर्वपक्षाक्षेप आशयः। अत्र एतावता पूर्वपक्षिणा व्यपेक्षावादिनं प्रति कश्चन आक्षेपः कृतः। तत्र पूर्वपक्षिणं प्रति पुनः समाधानं किम् उच्यते इति पश्यामः। प्राप्तोदक इत्यादि स्थले उदकपदे एव लक्षणा स्वीक्रियते अस्माभिः। उदकपदस्य शीघ्रोपस्थितिकत्वरूप विनिगमकात् उदक प्राप्तिकर्म इत्यर्थे लक्षणा प्राप्तपदं तु तात्पर्यग्राहकं बोध्यम् इति।
अत्र उदकपदे एव लक्षणा स्वीकारे किं बीजम् इति प्रश्नश्चेत् तत्र शीघ्रोपस्थितिकत्वरूप विनिगमकं सूचितमेव। प्राप्त इति पूर्वपदस्य यौगिकत्वेन, नाम योगः इत्युक्ते प्रकृतिप्रत्यय सम्बन्धः, ततः आगतः इत्यधिकारे विद्यमानेन योगाद्यच्च इति सूत्रेण ठञ् प्रत्यये कृते यौगिकः इति शब्दः निष्पन्नः। एवञ्च योग इत्यस्य प्रकृतिप्रत्यय सम्बन्धः, तेन प्रकृतिप्रत्यय सम्बन्ध ज्ञान पुरस्सरं ज्ञेयत्वेन इत्यर्थः यौगिकत्वेन इत्यस्य। एवञ्च पूर्वपदस्य नाम प्राप्त इत्यस्य यौगिकत्वेन तत्र लक्षणा स्वीकारार्थं धातु प्रत्यययोः तदर्थयोश्च ज्ञानम् आवश्यकम्। तज्ज्ञानपूर्विका च प्राप्त इत्यादि पूर्वपदे या लक्षणा सा विलम्बेन साध्या। अतः उदकपदे एव लक्षणायाः स्वीकारः इति युक्तिः अस्मन्मते। एवमपि उदकपदे लक्षणा इति स्वीकारेपि व्युत्पत्तिपक्षे उदकपदस्यापि यौगिकत्वं तुल्यं खलु इति प्रश्नः यदि भवता क्रियते चेत् शृणु। प्रत्ययानां सन्निहित पदार्थगत स्वार्थबोधकत्वम् इति व्युत्पत्ति बलेन यथा राजपुरुषमानय इत्यादौ राजपुरुष शब्दोत्तरस्य द्वितीया विभक्ति प्रत्ययार्थस्य तत्सन्निहिते पुरुषे एव अन्वयः न तु राज्ञी, अन्यथा द्विवचनापत्तिः। एवमेव पुरुषे आनयन कर्मत्व विरह ग्रह दशायां राजनी आनयन कर्मत्वान्वय तात्पर्येण राजपुरुषमानय इति प्रयोगापत्तिश्च। तादृश श्रवणानन्तरं तदर्थबोधे सति राजानयनापत्तिश्च इति। तस्मात् उक्तव्युत्पत्ति बलात् नाम सन्निहित पदार्थगत स्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्ति बलात् उदकपदे एव लक्षणाश्रयणस्य औचित्यं वर्तते इति। अत्र व्यपेक्षावादिनं प्रति पुनः आक्षेपः क्रियते एकार्थीभाववादिना। यथा प्रत्ययानां स्वसन्निहित पदार्थगत स्वार्थबोधकत्वम् इति व्युत्पत्तिः तव वर्तते, तथा घटः इत्यादौ घटादिपद घटकस्य चरमवर्णस्यैव वाचकत्वं भवतु तुल्यन्यायात् इति चेत् व्यपेक्षावादी अत्र समाधत्ते घटादिपदेषु प्रत्येकं वर्णेषु बोधकत्व सामर्थ्ये सत्यपि अतिरिक्ता शक्तिः कल्प्यैव कोशादौ विशिष्टस्यैव पाठात्। कोशादौ विशिष्टस्यैव पाठात् इत्युक्ते घटाद्यर्थे संकेत दर्शनात्। चरमवर्णस्य प्रत्ययेन सह अत्यंत सान्निध्येपि तथा बोध अननुभवात् समुदायस्यैव वाचकत्व कल्पनायुक्ता समासस्थले तु प्राप्तोदक इत्यादौ प्रत्ययस्य अत्यन्तं सन्निधिः उत्तरपदेनैव वर्तते इत्यतः तत्रैव लक्षणा स्वीक्रियते इति विशेषः। किंच घटादिपदेषु चरमवर्णस्यैव वाचकत्वं मीमांसकैः अंगीक्रियते एव, भवतु तत्रापि इष्टापत्तिः, कः क्लेशः इति अनया रीत्या व्यपेक्षावादिना स्वमत प्रदर्शने नाम व्यपेक्षा पक्ष स्वीकारे लाघवं वर्तते इत्यत्र युक्ति प्रदर्शनं कृतं। तन्मध्ये वैयाकरणैः नाम एकार्थीभाववादिभिः ये आक्षेपाः उपस्थापिताः तेषां सर्वेषामपि निराकरणं च व्यपेक्षावादिना स्वमतरीत्या कृतमस्ति। अनया रीत्या अस्मिन् पाठे यद्यद् वक्तव्यमासीत् तत्सर्वम् उक्तम्। अधुना अस्य पाठस्य सारः कथ्यते भवतां। नाम पाठे अस्मिन् यद्यद् अधीतं संक्षेपेण तस्य निर्वचनं क्रियते विषयस्य दृढीकरणाय। अपि च अग्रिमपाठे वक्ष्यमाणेनापि संगतिलाभः भविष्यति अनेन इति कृत्वा अस्य संक्षेपेण पुनः निरूपणं क्रियते। तत्र आदौ अस्माभिः वृत्तिस्वरूपं निरूपितं, तद्धि परार्थाभिधानं वृत्तिरिति। इयञ्च कृत्तद्धित समास एकशेष सनाद्यन्त धातुरूप पंचस्वपि वर्तते। इयं जहत्स्वार्था भेदेन द्विधा। तत्र अवयवार्थ निरपेक्षत्वे सति समुदायार्थ बोधिकात्वं जहत्स्वार्थात्वं, अवयवार्थ संवलित समुदायार्थ बोधिकात्वं अजहत्स्वार्थात्वं। रथंतरम नाम सामभेदः, शुश्रूषा नाम सेवा इति पूर्वस्याः उदाहरणं, राजपुरुष इत्यादौ अन्त्या नाम अजहत्स्वार्था वृत्तिः भवति। समासादि पंचसु वृत्तिषु च विशिष्टा शक्तिः सा च एकार्थीभावरूप इति शाब्दिकाः वदन्ति।
एकार्थी भावापेक्षया व्यपेक्षा स्वीकारे तु धवखदिरौ निष्कौशाम्बिः गोरथो इत्यादिषु साहित्य क्रांत्युक्त समासादि पंचसु वृत्तिषु विशिष्टा शक्तिः सा च एकार्थी भाव रूपा इति शाब्दिकाः वदन्ति। एकार्थी भावापेक्षया व्यपेक्षा स्वीकारे तु धवखदिरौ निष्कौशाम्बिः गोरथ इत्यादिषु साहित्य क्रांत्य युक्तादयो अर्थाः वाचनिका वाच्या इत्याशयः। अतैतस्मिन् व्यपेक्षायां सामर्थ्ये योऽसौ एकार्थी भावकृतः विशेषः स वक्तव्यः इति समर्थसूत्र भाष्यस्य आशयः। तद्विपरीततया नाम एतावता एकार्थी भावपक्षः स्वीकार्यः वृत्तिषु इत्युक्त्वा ततः तद्विपरीततया समासे न कापि विशिष्टा शक्तिः इति व्यपेक्षावादिनः नैयायिकमीमांसकादयः प्रवर्तन्ते। एतद् वक्तुं राजपुरुष इत्यादौ राजपदादेः सम्बन्धिनी लक्षणयैव राजसम्बन्धवदभिन्न पुरुष इति बोधात् तत्र शक्तिः अनपेक्षिता। अत एव राज्ञः पदार्थेकदेशत्वात् तत्र रिद्धस्य इत्यादि विशेषण योगो न पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन इति न्यायात् सविशेषणानां वृत्तिर्न वृत्तस्य विशेषण योगो न इति न्यायाच्च इत्यादिकं प्रतिपाद्य व्यपेक्षावादिनं प्रति मध्ये कांचन आक्षेपान् उद्भाव्य तस्य सर्वस्यापि समाधानञ्च व्यपेक्षावादिमतेन प्रकटितं। व्यपेक्षावादिना च समासे शक्त्य स्वीकारे लाघवमपि वर्तते इत्यत्र काश्चन युक्तयः प्रदर्शिता। यथा लक्षणया एव राजपुरुषादि समासस्थले निर्वाह संभवात् विवक्षाभेदात् राजपुरुष इति समस्तस्य राज्ञः पुरुष इति व्यस्तस्य च प्रयोग व्यवस्थायाः संभवात् विभाषा इति सूत्रम् अनावश्यकम्। एवमेव बहुव्युत्पत्ति भञ्जन रूप दोषोऽपि न इत्येतत् सर्वं प्रतिपादितम्। इतः परम अग्रिम पाठे व्यपेक्षावादी मत निराकरणम् एकार्थी भाव समर्थने च काश्चन युक्तयः तत्र भाष्यादि सिद्धान्तः इत्यादिकं सर्वं निरूपयिष्यते। अनया रीत्या समाप्तोऽयं पाठः। शुभमस्तु।